ॐ ग्लौं गं गणपते नमः श्रीगुरुभ्यो नमः श्रीगणनाथस्तोत्रं नमस्ते गणनाथाय ब्रह्मणे ब्रह्मरूपिणे अनाधानां प्रणाधाय विघ्नेशाय नमो नमः ज्येष्ठराजाय देवाय देवदेवेशमूर्तये अनादये परेशाय आदिपूज्याय ते नमः सर्वपूज्याय सर्वेषां सर्वरूपाय ते नमः सर्वादये परब्रह्मन् सर्वेषाय नमो नमः गजाकारस्वरूपाय गजाकारमयाय ते गजमस्तकधाराय गजेशाय नमो नमः आदिमध्यान्तभावाय आनन्दपतये नमः आदिमध्यान्तहीनायात् आदिमध्यान्तगायते सिद्धिबुद्धिप्रदात्रे च सिद्धिबुद्धिविहारिणे सिद्धिबुद्धिमयायैव ब्रह्मेशाय नमो नमः शिवायशक्तये चैव भानुरूपिणे मायिनां माययानाथ मोहदाय नमो नमः किं स्तौमि त्वां गणाधीश यत्र परे योगिनः शान्तिमापन्ना अतस्त्वां प्रणमाम्यहं रक्ष मां गर्भदुःखा स्वामेव शरणागतम् जन्म मृत्युविहीनं वै कुरुष्व ते पदप्रियम् इति श्रीमन्मुद्गले महापुराणे नवमखण्डे श्रीगणनाधस्तोत्रम्